ॐ नमो भगवते वासुदेवाय। अर्जुन उवाच किं नु नाम सहस्राणि जपदे च पुनः पुनः यानि नामानि दिव्यानि तानि चाचक्ष्य केशव। श्रीभगवानुवाच मत्स्यं कूर्मं वराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमालिं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजम् अनन्तं कृष्णगोपालं जपदो नास्ति पादकं गवां कोटिप्रधानस्य अश्वमेधशतस्य च कन्यादानसहस्राणां फलं प्राप्नोति मानवः अमावास्यां वा पौर्णमास्याम् एकादश्यां तथैव च सन्ध्याकाले स्मरे नित्यं प्रातःकाले तथैव च मध्याह्ने जपे नित्यं सर्वपापै प्रमुच्यते इति श्रीविष्णोः अष्टाविंशतिनामस्तोत्रं सम्पूर्णम्। ॐ नमो भगवते वासुदेवाय। अर्जुन उवाच किं नु नाम सहस्राणि जपदे च पुनः पुनः यानि नामानि दिव्यानि तानि चाचक्ष्य केशव। श्रीभगवानुवाच मत्स्यं कूर्मं वराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमालिं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजम् अनन्तं कृष्णगोपालं जपदो नास्ति पादकं गवां कोटिप्रधानस्य अश्वमेधशतस्य च कन्यादानसहस्राणां फलं प्राप्नोति मानवः अमावास्यां वा पौर्णमास्याम् एकादश्यां तथैव च सन्ध्याकाले स्मरे नित्यं प्रातःकाले तथैव च मध्याह्ने जपे नित्यं सर्वपापै प्रमुच्यते इति श्रीविष्णोः अष्टाविंशतिनामस्तोत्रं सम्पूर्णम्। ॐ नमो भगवते वासुदेवाय। अर्जुन उवाच किं नु नाम सहस्राणि जपदे च पुनः पुनः यानि नामानि दिव्यानि तानि चाचक्ष्य केशव। श्रीभगवानुवाच मत्स्यं कूर्मं वराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमालिं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं
श्रीधरं च वेदाङ्गं गरुडध्वजम् अनन्दं कृष्णगोपालं जगदो नास्ति पादकं गवां कोटिप्रधानस्य अश्वमेधशतस्य च कन्यादानसहस्राणां फलं प्राप्नोति मानवः अमावास्यां वा पौर्णमास्याम् एकादश्यां तथैव च सन्ध्याकाले स्मरे नित्यं प्रातःकाले तथैव च मध्याह्ने जपे नित्यं सर्वपापै प्रमुच्यते इति श्रीविष्णोः अष्टाविंशतिनामस्तोत्रं सम्पूर्णम्।